కనకధారా స్తోత్రం వందే వందారు మందార కందలం అమందానంద వందూ మందారీకందలం అమందానందోహవంధురం సింధురనం అస్గం హరేకభూషణమాశ్రయంతి భృంగాంగనెవ ముకులాం తమాలం అంగీకృత విభూతిరపాంగలీలీలా మాంగల్యదాస్ మంగలదేవతర్విదతి వదనే మురారే ప్రేమత్రపా ప్రణితాన్ని माला दृशोर्मधुकरीव महोत्पलेयासा मे स्त्रियं दिशतु सागरसम्भवायाः विश्वामरेन्द्रपदविभ्रमदानदक्षा मानन्दहेतुरधिकम् मुरविद्विषोऽपि ईषन्निषीदतु मयि क्षणमीक्षणार्धम् इन्दीवरोदरसहोदरमिन्दिरायाः आमीलिताक्षमधिगम्य मुदा मुकुन्द मानन्दकन्दमनिमेषमनङ्गतन्त्रम् आके करस्थितकनीकपक्ष्मनेत्रम् भूत्ये भवेन्म भुजङ्गशयाङ्गनाया कालाम्बुदालि धारादरे स्फुरति तडिदङ्गनी वा मातुः समस्तजगतां महनीय मूर्ति भद्राणि मे दिशतु भार्गवनन्दनाया बाह्वान्तरे मृदुतिस्रितकौस्तुभेया हारावळीव हरिणीलमयी कामप्रदा भगवतोऽपि कटाक्षमाला

इष्टाविशिष्टमतयोपि ययाधयार्दा दृष्टा श्रीविष्टमपदम् सुलभम् भजन्ते दृष्टिप्रहृष्टकमलोदरदीप्तिरिष्टाम् पुष्टिम् कृषिष्टमपुष्करविष्टरायाः गीर्देवतेति गरुडध्वजसुन्दरीति शाखम्बरीति शशशेखरवल्लभेति सृष्टिस्थितिप्रलयकेलुषु संस्थितायै తస్య నమస్తిభువనైక గురస్తరుణ్యై శ్రుత్యై నమోస్ శుభకర్మఫల ప్రసూత్యై రత్యై నమోస్ రమణీయ గురాయై శక్త నమోస్ సతపత్రనికేతనాయ పుష్టై నమోస్ పురుషోత్తమవల్లభాయ నమోస్ నాళీీకాని బాణనాయ నమోస్ దుగ్ధోదజన్మభూమ్యై నమోస్ సోమామృతసోదరాయ నమోస్ నారాయణ వల్ల నమోస్ హేమాంబుజికాయ నమోస్తు భూమండల నమోస్తు నాయకాయ నమోస్ దేవాదిదయాపరాయ నమోస్ షాజ్గాయుధవల్లభాయ నమోస్తు దేవ్యై భృగునందనాయే నమోస్తు విష్ణురు నమోస్తు లక్ష్మీ కమలాలయాయే నమోస్తు దామోదర దామోదరవల్లభాయ నమోస్తు కన్య కమలేక్షనాయే నమోస్తు భూచ్యై భువన ప్రసూత్యై నమోస్తు నమోస్ దేవాదివిరచితయ నమోస్తు నందాత్మజ వల్లభాయ सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सरूरुहाक्षी त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातरणिशम् कल्यन्तु मान्ये यत्कटाक्षसमुपासनाविधिः सेवकस्य सकलार्धसम्पदा सन्तनोति वचनाङ्गमानसैस्त्वाम् मुरारिहृदयेश्वरीम् भजे सरसिजनयने सरोजहस्ते धवलतरांशुकगन्धमाल्यशोभे

प्रथमम् पात्रमकृत्रिमम् दयायाः बिल्वाटवीमज्जलसरोजे सहस्रपत्रे सुखसन्निविष्टाम् अष्टापदाम्बुरुहापाणिपद्माम् सुवर्णवर्णाम् प्रणमामि लक्ष्मीं लक्ष्मीम् कमलासनपाणिलाललाटे लिखितामक्षरपङ्क्तिमस्य जन्तोः परिमाझयमातरङ्गिनाथे धनिकद्वारनिवासदुःखदुग्रीम् अम्बोरुहम् जन्मगृहम् भवत् वक्षस्थलं वचुगृहम् मुरारे कारुण्यता कल्पय पद्मवासे लीलागृहं मे हृदया रविन्दम् स्तुवन्ति ये स्तुतिविरमुरन्वहम् त्रयीमयीं त्रिभुवनमातरम् रमाम् गुणाधिकाम् गुरुतरभाग्यबाजिनो भवन्ति ते भुविबुधभाविताशयाः श्रीशङ्कराचार्यनिर्मितम् कनकधारास्तोत्रम् सम्पूर्णम्